अभिवादे अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। आन्ध्रप्रदेशे राष्ट्रीय जनतांत्रिक संयुतेः नेता चंद्रबाबू नायडू अद्य स्वीकुर्यात् मुख्यमंत्रित्वेन शपथवचनं। प्रधानमंत्री नरेंद्र मोदी, गृहमंत्री अमित शाह, भाजपाध्यक्षः जेपी नड्डा अन्ये च गणमान्याः भवेयुः तत्र उपस्थिताः। ओडिशा राज्ये अद्य संघटेत् भाजपा प्रशासनं। मोहन चरण मांझी अद्य स्वीकुर्यात् मुख्यमंत्रिपदस्य शपथं। केवी सिंहः, प्रवाती परिदा च उपमुख्यमन्त्रिणौ भवेताम्। भुवनेश्वरस्य जनता मैदान इत्यत्र भवितव्ये भव्य समारोहे सहभागं कुर्यात् प्रधानमंत्री नरेंद्र मोदी। जम्मूकश्मीरस्य कठुआ डोडा स्थलयोः अभवत् आतङ्क्याक्रमणं। कठुआ इत्यत्र एकः आतङ्की हतः, डोडा इत्यत्र च 5 भटाः व्रणिताः जाताः। तत्रैव रियासी इत्यत्र जाते आतङ्क्याक्रमणे संलग्नयोः आतङ्किनोः स्केच इति प्रतीकचित्रं प्रकाश्य 20 लक्षरूप्यकाणां राशिः अपि उद्घोषितः। लेफ्टिनेंट जनरल पदासीनः उपेन्द्र द्विवेदी भविष्यति देशस्य नूतनः सेनाप्रमुखः। जून मासस्य 30 दिनाङ्के असौ वर्तमानसेनाध्यक्षस्य जनरल मनोज पाण्डे इत्यस्य स्थानं स्वीकरिष्यति। रशिया देशस्य सेनायां सम्मिलितयोः द्वयोः भारतीयसैनिकयोः अभवत् मृत्युः। विदेशमन्त्रालयेन स्वनागरिकाणां कुशलतया प्रत्यागमनाय प्रयासः तीव्रीकृतः। उक्तं यत् रशिया देशस्य सेनायां भारतीयानां नियुक्तिः भवेत् विहिता। T20 विश्वचषक प्रतियोगितायाम् अद्य भारतं सम्मुखीकुर्यात् संयुक्तराज्यामेरिकादेशीयं दलम्। विजयरथे आरूढयोः दलद्वयोः अपि दृष्टिः शीर्षाष्टक्रमे स्थानावाप्तये। अथ वार्ताः विस्तरेण। तेलुगुदेशं पार्टी इति दलस्य प्रमुखः चंद्रबाबू नायडू अद्य आन्ध्रप्रदेशस्य मुख्यमन्त्रिरूपेण शपथं स्वीकुर्यात्। शपथग्रहणसमारोहे प्रधानमंत्री नरेंद्र मोदी, केन्द्रीय गृहमंत्री अमित शाह अथ अनेके गणमान्यनेतारः सम्मिलिताः भवेयुः। एतस्मिन् शपथग्रहणसमारोहे 1 लक्षाधिकाः जनाः सम्मिलिताः भविष्यन्ति इति संभावना अस्ति। चंद्रबाबू नायडू चतुर्थवारं मुख्यमंत्री भविष्यति। सः केसरपल्ली IT पार्क इत्यत्र प्रातः 7:17 शपथं स्वीकुर्यात्। चंद्रबाबू नायडू NDA इति संयुत्या स्वीयनेतृरूपेण चितः। चंद्रबाबू नायडू प्रथमवारं 95-1990 वर्षे मुख्यमंत्रिरूपेण चितः आसीत्। 24-2000 निर्वाचनेषु उत्कृष्टजयानन्तरं सः चतुर्थवारं मुख्यमंत्रिरूपेण प्रत्यागच्छति। तत्रैव आन्ध्रप्रदेशस्य मुख्यमंत्रिरूपेण स्वीयशपथग्रहणात् एकदिवसपूर्वमेव चंद्रबाबू नायडू घोषणामकरोत् यत् अमरावती राज्यस्य एकमात्र राजधानीत्वेन स्थास्यति इति। चंद्रबाबू नायडू अद्य आन्ध्रप्रदेशस्य मुख्यमंत्रिरूपेण शपथं स्वीकुर्यात्। शपथग्रहणसमारोहे प्रधानमंत्री नरेंद्र मोदी उपस्थितः भवेत्। ओडिशा राज्ये प्रथमवारं भाजपा प्रशासनस्य शपथग्रहणसज्जताः पूर्णाः जाताः। ओडिशा राज्यस्य नूतनः मुख्यमंत्री मोहन मांझी इत्यसौ भविष्यति। गतदिने भाजपा विधायकदलस्य उपवेशनस्य अनन्तरम् एतस्य निर्णयस्य घोषणा अभवत्। भाजपा विधायकः प्रवाती परिदा इत्यसौ अथ विधायकः केवी सिंहदेवः ओडिशा राज्ये प्रथमक्रमे निर्मिते भाजपा प्रशासने उपमुख्यमन्त्रिणौ भवेताम्। शपथग्रहणसमारोहः अद्य बुधवासरे संकल्पितः अस्ति। जम्मूकश्मीरे द्वयोः स्थानयोः आतङ्कवादीनाम् आक्रमणम् अभवत्। कठुआ इत्यत्र अन्ताराष्ट्रियसीमायाः समीपे हीरानगरक्षेत्रस्य सैदाग्रामे आतङ्कवादिभिः एकस्मिन् गृहे आक्रमणं कृतम्। आक्रमणविषये सूचनां प्राप्य सुरक्षाबलस्य एकं दलं तत्र गतवत्। गतरात्रौ द्वयोः एकः आतङ्कवादी संघर्षे मृतः, अपरः च पलायितुं समर्थः अभवत्। तत्र अन्वेषणाभियानं प्रचलत् अस्ति। अस्मिन् आक्रमणे एकः नागरिकः व्रणितः अस्ति अथ 5 भटाः अपि व्रणिताः इति सूच्यन्ते। पलायितस्य आतङ्कवादिनः अन्वेषणार्थं ड्रोन यन्त्रस्य उपयोगः तत्र क्रियमाणः अस्ति। डोडा नगरस्य
चत्तरगलाक्षेत्रे सुरक्षाबलानाम् आतङ्कवादिनः च मध्ये संघर्षः तत्र जायमानः अस्ति। सुरक्षाबलं पूर्णतया तत्र सज्जमस्ति। भाजपा विधायकदलस्य नेता मोहनचरण माझी इत्यसौ अद्य बुधवासरे ओडिशाराज्यस्य मुख्यमन्त्रित्वेन पदस्य शपथं स्वीकुर्यात्। मोहनचरण माझी इत्यसौ उक्तवान् यत् मुख्यमन्त्रीपदस्य शपथग्रहणानन्तरं सः महाप्रभोः जगन्नाथस्य दर्शनार्थं पुरीं गमिष्यति। अथ भगवतः जगन्नाथस्य आशीर्वादं स्वीकृत्य दायित्वं सम्भालयिष्यति इति। शपथ पाठ के बाद हम सेक्रेटरिएट आएंगे और उसके बाद हम पूरी जाएंगे, महाप्रभु जगन्नाथ के दर्शन के लिए जाएंगे और पूरी दर्शन के लिए में जाएंगे। और दर्शन के बाद हमारा अगला कार्यक्रम हम निश्चित भाव में आपके पास रखेंगे। मार्ग परिवहन मंत्रालये राज्यमंत्री अजय टम्टा इत्येषः प्रधानमन्त्रिणः नरेन्द्रमोदिनः आभारं प्रकटयन् 10 वर्षेषु कृतानां विकासकार्याणाम् उल्लेखं कृतवान्। अजय टम्टा इत्यसौ उक्तवान् यत् 10 वर्षेषु मार्गपरिवहनक्षेत्रे संक्रान्तिः आयाता। देशे यात्राकालः अपेक्षया न्यूनः जातः। सहैव अजय टम्टा इत्येषः स्वीय संसदीयक्षेत्रस्य लोकान् प्रति आभारम् अपि प्रकटितवान्। मैं जैसा देख रहा हूँ कि हमारी सारी दूरी कम हुई है, क्योंकि अच्छी रोडें बनी हैं, 4 लेन, 6 लेन, एक्सप्रेसवे, ऐसे एलिवेटेड रोड्स, ऐसी हमारी बहुत सारी चीज़ें बनी हैं जिसका हम लाभ ले रहे हैं। और आने वाले समय के अंदर जो देश की दूरी, जो ट्रांसपोर्ट सेक्टर के अंदर हमारा जो लंबे घंटों के इंतज़ार के बाद हम पहुंचते थे, वो दूरी भी कम हुई है। रियासी इत्यत्र बसयाने गोलिकाप्रहारप्रकरणे एकस्य आतङ्कवादिनः प्रतीकचित्रं ख्यापयित्वा 20 लक्षरूप्यकाणां पुरस्कारः घोषितः। जम्मूकश्मीरादिलक्षम् एतत् उद्घुष्टवत्। जम्मूकश्मीरारक्षिबलम् एतत् उद्घुष्टवत्। रविवासरे सायं रियासी जनपदे तीर्थयात्रिणः बसयानस्य उपरि आतङ्कवादिनः आक्रमणं कृतवन्तः। आतङ्कवादिनः विषये सूचनां प्रदातुं रियासी आरक्षिदलेन दूरभाषसङ्ख्याः अपि प्रकाशिताः सन्ति। देशस्य 7 राज्यानां 13 विधानसभासनेषु उपनिर्वाचनस्य तिथिः घोषिता जाता। 7 राज्यानां 13 विधानसभासनेषु जुलै मासस्य 10 दिनाङ्के मतदानं भविष्यति। जुलै मासस्य 13 दिनाङ्के च परिणामोद्घोषणा भवेत्। निर्वाचनायोगानुसारं पश्चिमबङ्गालराज्यस्य 4, हिमाचलप्रदेशस्य 3, उत्तराखण्डराज्यस्य 2 आसनयोः उपनिर्वाचनं भविष्यति। एतदतिरिक्तं तमिलनाडु, मध्यप्रदेश, पञ्जाब, बिहारराज्येषु अपि एकस्मिन् आसने उपनिर्वाचनं भविष्यति। एतेषाम् आसनानां विषये सूचना जून मासस्य 14 दिनाङ्के प्रकाशिता भविष्यति। उपनिर्वाचनाय नामाङ्कनस्य अन्तिमतिथिः जून मासस्य 21 दिनाङ्कः अस्ति। नामाङ्कनपत्राणाम् अन्वीक्षणं जून मासस्य 24 दिनाङ्के भविष्यति। अथ नामाङ्कनप्रत्यावर्तनस्य अन्तिमतिथिः जून मासस्य 26 दिनाङ्कः निर्धारितः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी देशे विदेशेषु च विद्यमानान् स्वसमर्थकान् प्रति आग्रहं कृतवान् यत् ते जनसञ्चारपटललेखाभ्यः मोदी का परिवार इति पदम् अधुना अपसारयेयुः। असौ एक्स इति जनसञ्चारपटले लिखितवान् यत् निर्वाचनाभियानस्य अवधौ समग्रैः भारतवासिभिः मां प्रति स्नेहप्रदर्शनक्रमे प्रतीकरूपेण स्वीयासु जनसञ्चारलेखासु मोदी का परिवार इति योजितम्। एतेन अहं शक्तिवान् जातः। भारतस्य जनतया क्रमशः तृतीयवारं राष्ट्रियजनतान्त्रिकसंयुत्यै बहुमतं प्रदत्तम्। एतत् हि एकप्रकारकं कीर्तिमानमस्ति। अथ वयं स्वदेशाय सततं कार्याणि कुर्याम इत्येतदर्थं जनादेशः अस्ति। वयं सर्वे अपि कुटुम्बिनः स्मः इति सन्देशः प्रभाविरीत्या आलक्षितं गतः। अधुना पुनः अहं भारतवासिनः प्रति धन्यवादवचांसि प्रकटयामि। अथ अनुरोधं करोमि यत् भवन्तः जनसञ्चारमाध्यमेषु स्वीयलेखातः मोदी का परिवार इति अपसारयन्तु। यत् नाम तत्र दृश्यमानमासीत् तत्तु परिवर्तयितुं शक्नुमः, परं भारतस्य प्रगत्यै प्रयासरतेन परिवाररूपेण अस्माकं स्नेहबन्धः सुदृढः स्थायी च अस्ति इति।
लेफ्टिनेंट जनरल उपेन्द्रः द्विवेदी देशस्य अग्रिमः सेनाप्रमुखः भविष्यति। सः वर्तमानस्य सेनाप्रमुखस्य जनरल मनोज पाण्डेय इत्यस्य स्थानं जून मासस्य 30 दिनाङ्के स्वीकरिष्यति। परम विशिष्टसेवापदकेन अतिविशिष्टसेवापदकेन च पुरस्कृतः लेफ्टिनेंट जनरल द्विवेदी जम्मूकश्मीरे दीर्घकालात् सेवारतः अस्ति। अवधेयं यत् जनरल मनोज पाण्डेयः सेवायाम् एकमासस्य विस्तरं प्राप्तवान् आसीत्। तस्य कार्यकालः मे मासस्य 31 दिनाङ्के पूर्णः अभवत्, किन्तु प्रशासनेन तस्मै देशे सामान्यनिर्वाचनानां मध्ये एकमासस्य विस्ताराय निर्णयः कृतः आसीत्। दिल्ली जलसङ्कटविषये प्रतिक्रियारूपेण दिल्ल्यां भाजपादलाध्यक्षः वीरेन्द्र सचदेवाः आम आदमी पार्टी इति दलस्य नेत्रीम् आतिशीं मिथ्याभाषणाय आरोपितवान्। तेन उक्तं यत् दिल्ली हरियाणा प्रशासनयोः अधिकारिणः मुनकजलप्रणाल्याः संयुक्तरूपेण भ्रमणं कृतवन्तः। तेषां वृत्ते लिखितमस्ति यत् हरियाणा राज्यं पूर्णतया जलं प्रददाति इति। इनको अगर प्रोटेस्ट करना था तो अपनी ही पार्टी के कार्यालय या जल बोर्ड पे प्रोटेस्ट करना चाहिए था। मैंने पहले कहा कि आम आदमी पार्टी की मंत्री आतिशी मार लेना मतलब झूठ बोलना। कल 9 तारीख शाम को दिल्ली सरकार और हरियाणा सरकार के अधिकारी जॉइंट विजिट करके आए थे मुनक नहर पे कि हरियाणा पानी कितना दे रहा है। दोनों की रिपोर्ट है कि पानी पूरा मिल रहा है। कल हरियाणा ने 2289 क्यूसेक पानी मुनक से छोड़ा है और मुनक से ककोरी जो सप्लाई गई है दिल्ली को वो 1161.084 गया है, जो इनका कोटा है 1050, उससे भी ज़्यादा। ये दिल्ली सरकार की साजिश है। इनको सिर्फ पैसा कमाना है, भ्रष्टाचार करना है, चोरी करना है। और अब क्योंकि दिल्ली गर्मी से बेहाल है, पानी के लिए एक एक बूंद को तरस रही है, तो इस तरह के झूठे प्रदर्शन करके ये सिर्फ अपनी बची साख बचाने की कोशिश करें जो ऑलरेडी धूमिल हो चुकी है। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।